श्रीगुरुभ्यो नमः। इदानीम् उपनिषत् सन्दर्भः पठ्यते। गायत्री प्रकरणं, गायत्र्युपासनस्य प्रकरणं प्रथमतः द्रष्टव्यं। तावदेव। तत्रैव तृतीयाध्याये 12 खण्डः। 12 खण्डे इदम् आयाति। गायत्री वा इदगं सर्वं भूतं यदिदं किञ्च वाग्वै गायत्री वाग्वा इदगं सर्वं भूतं गायति च त्रायते च इति। अत्रैव अस्माकं ब्रह्मलिङ्गं लभ्यते। गायत्री वा इदं सर्वम् इति अस्ति। सर्वं खल्विदं ब्रह्म इतिवत् गायत्री वा इदं सर्वम् इत्यस्ति। अनेन सर्वात्मकत्वम् इदं ब्रह्मणो लिङ्गं गायत्र्याः विशेषणत्वेन प्रदर्श्यते। तस्मात् अत्र केवलं गायत्री न विवक्षिता, किन्तु ब्रह्म विवक्षितम् इति। गायत्र्युपहितं ब्रह्म उपास्यत्वेन विवक्षितम् इति निर्णयः क्रियते। गायत्री वा इदगं सर्वं भूतं यदिदं किञ्च गायत्री वा, अत्र भाष्यं पठामि। गायत्री वा इत्यवधारणार्थो वैशब्दः, सूत्रभाष्यं न, उपनिषद्भाष्यम्। इदं सर्वं भूतं प्राणिजातं यत्किञ्च स्थावरं जङ्गमं वा तत्सर्वं गायत्री एव। तस्मात् छन्दोमात्रायाः सर्वभूतत्वम् अनुपपन्नमिति गायत्रीकारणं वाचं। गायत्र्याः कथं सर्वभूतात्मकत्वमिति, तदर्थं वाग्वै गायत्री इत्यारब्धं। वाग्वा इदं सर्वं भूतं गायति च त्रायते च। वागेव सर्वं गायति, सर्वं भूतं गायति, त्रायते च इति सः तत्र अर्थवादः। अनन्तरं या वै सा गायत्री इयं वाव सा सेयं पृथिवी अस्यां हि इदं सर्वं भूतं प्रतिष्ठितम् एतामेव नातिशीयते। इदानीं किं जातं द्वितीयवाक्येन, या वै सा गायत्री, पूर्वोक्ता या गायत्री, इयं वाव सा येयं पृथिवी, गायत्री पृथिव्यात्मिका इति अग्रे पुनः वर्णनम्। इदं सर्वं भूतं प्रतिष्ठितं, पृथिव्यामेव इदं भूतं सर्वं प्रतिष्ठितं, तस्मात् गायत्री पृथिव्यात्मिका। अतः एतामेव न अतिशीयते, एतां न उल्लङ्घ्य अग्रे तीर्त्वा न गच्छन्ति भूतानि। अनन्तरं तृतीयवाक्यं, या वै सा पृथिवी इयं वाव सा यदिदम् अस्मिन् पुरुषे शरीरम् अस्मिन् हि इमे प्राणा प्रतिष्ठिता। या वै पृथिवी इत्युक्तं सा इदं शरीरम् इति शरीरात्मकत्वं पुनः उच्यते। अस्मिन् हि इमे प्राणा प्रतिष्ठिता एतदेव न अतिशीयन्ते। अस्मिन् शरीररूपे पृथिव्यां, शरीररूपायां पृथिव्यां प्राणाः प्रतिष्ठिताः, तस्मादेव एतस्य अतिक्रमणं न करोति। यद्वै तत्पुरुषे शरीरम् इदं वाव तत् यदिदम् अस्मिन् अन्तःपुरुषे हृदयम् अस्मिन् हि इमे प्राणाः प्रतिष्ठिताः। इतोपि पुरुषस्य शरीरम् इत्युक्तं शरीरस्य अन्तः हृदयम् इति पर्यन्तम् आगतं। तस्मिन् हि इमे प्राणाः प्रतिष्ठिता एतदेव न अतिशीयन्ते। सैषा चतुष्पदा षड्विधा गायत्री तदेतद् ऋचा अभ्युक्तम्। एतावता समाप्तम्। इदानीं किञ्चित् सर्वात्मकत्वम् उक्त्वा तस्य विवरणमिव एतदात्मकं तदात्मकम् इत्येवं रीत्या अनेकात्मकत्वम् उक्तमस्ति। सैषा चतुष्पदा षड्विधा गायत्री इति उपसंहारः कृतः। अनन्तरं तावानस्य महिमा इति मन्त्रवर्णः आगच्छति। तावानस्य महिमा ततो जायांश्च पुरुषः पादोस्य सर्वाभूतानि त्रिपादस्य अमृतं दिवि। अत्र किं जातं, सैषा चतुष्पदा षड्विधा गायत्री। भाष्यं पठामि। सैषा चतुष्पदा गायत्री इति अस्ति। गायत्री पादत्रयात्मिका खलु, पादचतुष्टयात्मिका कथम् इत्युक्ते षडक्षरपदा इति तत्र श्रुत्या एव व्याख्यानं कृतं। चतुष्पदा इत्युक्ते गायत्र्याम् एकैकस्मिन् पादे 8 अक्षराणि यदा गण्यन्ते तदा 3 पादाः। तत्र षडक्षरं पर्यन्तं गणयित्वा पश्यन्तु तर्हि 4 पादाः लभ्यन्ते इति श्रुतेर्विवक्षा। एकैकस्मिन् पादे 6 अक्षराणि गृह्यन्ते चेत् 4 पादाः इति एवं गणयितुं शक्यते। तत्र उपासनार्थं कल्पनमित्येव। एवं रीत्या सैषा चतुष्पदा
षडक्षरपद इति व्याख्यानं। छन्दोरूपा सती भवति गायत्री षड्विधा। एवं च षडक्षराणि षडक्षराणि गणयित्वा यदा 4 पादाः गायत्र्याः कल्प्यन्ते तद्वदेव अत्र षड्विधा अपि गायत्री भवति। षड्विधा कथं भवति? षड्विधा वाक् भूत पृथिवी शरीर हृदय प्राणरूपा। पूर्वं वर्णितं खलु इदानीं वाग्रूपा इत्युक्तं, पृथ्वीरूपा इत्युक्तं, शरीररूपा इत्युक्तं, हृदयरूपा इत्युक्तं, प्राणरूपा इत्युक्तं। वाक्प्राणयोः अन्यार्थनिर्दिष्टयोरपि गायत्री प्रकारत्वम् अन्यथा षड्विधसङ्ख्यापूर्णानुपपत्तेः। अयं विशेषः। अत्र षड्विधा इत्युक्तं, षड्विधा इत्युक्ते षट्प्रकारेण गायत्री चिन्तनीयत्वेन उक्ता वर्तते। षट्पदार्थात्मकत्वं वक्तव्यं। तत्र सैषा वाक् इत्यनेन वागात्मकत्वम् उक्तम्। एवं खलु? गायत्री वा इदं सर्वं भूतं यदिदं किञ्च वाग्वै गायत्री वागात्मकत्वम् उक्तम्, एकं जातम्। अनन्तरं या वै सा गायत्री इयं वाव सा येयं पृथिवी पृथिव्यात्मकत्वम् उक्तम्। अनन्तरं या वै सा पृथिवी इयं वाव सा यदिदम् अस्मिन् पुरुषे शरीरं शरीरात्मकत्वम् उक्तं। त्रयं जातं वा? अनन्तरं यद्वै तत्पुरुषे शरीरम् इदं वाव तत् यदिदम् अस्मिन् अन्तःपुरुषे हृदयं हृदयात्मकत्वम् उक्तं। 4 जाताः अंशाः। अनन्तरं हृदयम् अस्मिन् हि इमे प्राणाः प्रतिष्ठिताः, तावदेव अस्ति। प्राणात्मकत्वं नोक्तं। तर्हि 4 एव अंशाः आगताः। वाक्प्राणयोः अन्यार्थनिर्दिष्टयोरपि गायत्री प्रकारत्वम्। षड्विधत्वं कथञ्चित् सम्पादनीयमित्येव न भवति वा? वाग्वै गायत्री इत्युक्तं, परन्तु तदा अन्यार्थम् उक्तं। गायत्री वा इदं सर्वं भूतम् इति भूतात्मकत्वमेव प्रथमतः उक्तं। वागात्मकत्वं तदर्थं तदुपपादनाय वागात्मकत्वम् उक्तम्। एवञ्च अन्यार्थनिर्दिष्टं चेदपि गायत्र्यां तदपि प्रकारः इति चिन्तनीयम्। एवञ्च एवं यदा विचार्यते तर्हि भूतात्मकत्वम् उक्तं, वागात्मकत्वम् उक्तं, प्राणात्मकत्वं नोक्तं चेदपि स्वीकर्तव्यं। पृथिव्यात्मकत्वम् उक्तं, शरीरात्मकत्वम् उक्तं, हृदयात्मकत्वम् उक्तम्। एवं षड्विधा इति गणनीयम्। अस्तु, तावदेव पर्याप्तं। तदपेक्षया तत्र पराक्रमः मास्तु। अनन्तरं मृग आगच्छति। अनन्तरं किमस्ति? सा ब्रह्मरूपा इति सर्वात्मकत्वस्य उक्तत्वात्। कथम् आनीतं सर्वात्मकत्वं तस्याः? नाम भागात्मकत्वात् सर्वे पदार्थाः वाचा उच्यन्ते इत्यतः तदात्मकत्वं प्रतिपाद्यते। अत एव तत्र अर्थवादछायया उक्तं वागात्मकत्वम् अस्ति। अर्थवादछायया उक्तम् इत्येव भाति, परन्तु अत्र षड्विधत्वम् उक्त्वा उपसंहारः क्रियते खलु श्रुत्या। तस्मात् अर्थवादार्थम् उक्तं चेदपि तदपि सङ्ग्राह्यम् इति भाष्यकारैः उक्तम्। इदानीं गायत्री नाम छन्दोरूपा इति स्वीक्रियते चेदपि छन्दसा सर्वे पदार्थाः उच्यन्ते, नाम वाचा उच्यन्ते इत्यतः छन्दोरूपा एव गायत्री सर्वात्मिका इत्यपि स्वीकर्तुं शक्यते। अत एव तत्र न उपक्रमे किमुक्तमस्ति? गायत्री वा इदं सर्वम् इति प्रतिज्ञा वर्तते। सर्वम् इति प्रतिज्ञा। कथं सर्वात्मकत्वम् इत्युक्तौ वाग्रूपत्वात् गायत्र्याः तत्तदभिधेयत्वं सर्वेषु वर्तते इत्यतः सर्वात्मकत्वं। मुख्यं सर्वात्मकत्वं नोक्तम् इति भाति भवतः, तथा वा? तथा न। इदानीं मुख्यं सर्वात्मकत्वम् उक्तम् इति स्वीकारेपि दोषो नास्ति। मुख्यं सर्वात्मकत्वं नाम व्यावहारिकं ब्रह्मणः यत् सर्वात्मकत्वं तदेव अत्र उक्तं। तस्य अर्थवादविधया अन्यत् सर्वम् उक्तम् इति स्वीकर्तुं शक्यते। मुख्यं नाम तावदेव सर्वं खल्विदं ब्रह्म इत्यत्र उक्तं सर्वात्मकत्वं।
सर्वं खल्विदं ब्रह्म इत्यत्र यादृशं सर्वात्मकत्वम् उक्तं ब्रह्मणः तदेव अत्र गायत्र्याः गायत्री वा इदं सर्वम् इत्यनेन उच्यते। नाम किम् इति ज्ञायते किन्तु तदेव उक्तम् इति कथं नाम तदेव कुतः स्वीकर्तुं न शक्यते अत्र अर्थवादः उभयत्र समानः खलु योजने तौल्यमस्ति कुत्र सर्वात्मकत्वे समानता मुख्यं सर्वात्मकत्वं स्वीक्रियते चेदपि एवमेव योजनीयमस्ति। मुख्यस्य सर्वात्मकत्वस्य ब्रह्मणः यादृशं सर्वात्मकत्वं तन् मुख्यमिति स्वीकुर्मः तस्य सर्वात्मकत्वस्य अस्य स्वीकारे बाधकं किं बाधकाभावे तदेव स्वीकर्तव्यं तावदेव बाधकं नास्ति चेत् तदेव सर्वात्मकत्वं स्वीकर्तव्यम् इति। अर्थवादस्तु तत्रापि अस्ति अत्रापि अस्ति तज्जलानिति शान्त उपासीता इति तत्रापि अस्ति। शङ्का आगच्छति गायत्री शब्दः छन्दसि एव रूढः एवं तस्मात् उपक्रमे अपि अस्ति तस्मात् झटिति तस्यैव प्रतीतिर्जायते तस्मात् तत्र योजनं सम्भवति चेत् कथम् अत्रैव योजनीयमिति कथम् आगच्छति तत्र नियामकम् इति न गायत्र्याः सर्वात्मकत्वम् उच्यते चेत् तत् प्रातिभासिकं सर्वात्मकत्वम् इति स्वीकर्तव्यं भविष्यति। अन्यत् सर्वम् अर्थवादः इत्येव। अर्थवादः अन्यत् सर्वम् इत्यत्र विरोधो नास्ति अस्माकमपि सम्मतम्। अर्थवादो नाम उपासनार्थम् अर्थवादः इति न वक्तव्यम् उपासनार्थं चिन्तनीयत्वेन उपदेशः चिन्तनीयत्वेन उपदिष्टम् इदं सर्वात्मकत्वं मुख्यम् इति स्वीकारे बाधकं नास्ति चेत् तत् स्वीक्रियते तावदेव। किं बाधकं गायत्री इति पदं वर्तते इति वा गायत्री इति पदं बाधकं न भवति इति उच्यते। कुतः केवलस्य ब्रह्मणः सर्वात्मकत्वेन उपासनम् अत्र न विवक्षितं किन्तु गायत्र्युपहितस्य ब्रह्मणः इति स्वीक्रियताम् इति लक्षणाश्रीयते गायत्री पद तत् सत्यं परन्तु लक्षणा अपि इयं जहल्लक्षणा मास्तु अजहल्लक्षणा स्वीक्रियताम् इति। अजहल्लक्षणा स्वीकार्ये किं पक्षद्वयमपि उक्तं भाष्ये अजहल्लक्षणा स्वीकारपक्षः प्रथमतः अजहल्लक्षणायां गायत्रीपदस्य गायत्री छन्दः इत्यर्थः न त्यज्यते। किं क्रियते तर्हि गायत्री छन्दसा उपहितं ब्रह्मस्वरूपम् अत्र विवक्षितम् इति स्वीक्रियते। तदस्तु परन्तु लिङ्गं लब्धं सर्वात्मकत्वं लिङ्गं लब्धं तावन्मात्रं न अत्र ब्रह्मणप्रतिपादिका ऋक् लब्धा तावानस्य महिमा ततो जायांश्च पुरुषः इत्यादि अन्यत्र अस्तु तत् इदानीम् अयं तु विचारस्य विषयः भाष्ये एव पश्यामः। इदानीं भाष्यमेव मया तु इदानीम् इदं तु किमर्थम् उद्घाटितं नाम प्रकरणम् एवमस्ति तत् प्रदर्शनाय एव। आम् इति इदानीं निर्णेतव्यमस्ति पश्यामः। छन्दोभिधानान्नेति चेन्न तथा चेतोर्पणदिगदा तथा हि दर्शनं वेगेन पठितुं शक्यते। इदं प्रकरणं ज्ञातमिति कृत्वा अद्य अधिकरणं समापनीयम्। अथ यदुक्तं पूर्वस्मिन्नपि वाक्ये न ब्रह्म अभिहितमस्ति गायत्री वा इदं सर्वं भूतं यदिदं किञ्च इति गायत्र्याख्यस्य छन्दसः अभिहितत्वादिति। एवं प्रश्नः गायत्री छन्दः खलु अभिहितं तत् परिहर्तव्यं। कथं पुनः छन्दोभिधानात् न ब्रह्म अभिहितम् इति शक्यते वक्तुं। पश्यतु सिद्धान्ती वदति अत्र छन्दः न अभिहितम् इति वयं न वदामः। छन्दसः गायत्री छन्दसः कथनं तु जातं तावता ब्रह्म न अभिहितम् इति कथं भवता वक्तुं शक्यते। यावता तावानस्य महिमा इत्येतस्यां ऋचि चतुष्पात् ब्रह्म दर्शितं चतुष्पात् ब्रह्म तत्र दर्शितं तावानस्य महिमा ततो ज्यायांश्च पुरुषः त्रिपादस्य अमृतं दिवि इति उक्तं खलु। पादोस्य सर्वाभूतानि त्रिपादस्य अमृतं दिवि इत्युक्तं। तर्हि अत्रापि सर्वं भूतं गायत्री वा इदं सर्वं भूतम् इति अत्रापि अस्ति। चतुष्पात्वं च उक्तं गायत्र्याः षडक्षरविभागं कृत्वा चतुष्पात्वम् उक्तं ब्रह्मणोपि चतुष्पात्वम् उच्यते। तस्मात् अत्र यावता तावानस्य महिमा इत्येतस्यां ऋचि चतुष्पात् ब्रह्म दर्शितं नैतदस्ति गायत्री वा इदं सर्वम् इति। गायत्रीमुपक्रम्य तामेव पृथिवी शरीर हृदय वाक् प्राण भूत पृथिवी शरीर हृदय वाक् प्राण प्रभेदैर्व्याख्याय
सैषा चतुष्पदा गायत्री तदेतस्याम् अभ्यनूक्तं तावानस्य महिमा इति तस्यामेव व्याख्यातरूपायां गायत्र्याम् उदाहृतो मन्त्रः कथम् अकस्मात् ब्रह्म चतुष्पादभिदध्यात् पूर्वमेव उक्तम् इदं सर्वं किल नास्ति वा अस्तु एकवारं पठामः सैषा चतुष्पदा षड्विधा गायत्री पूर्वपक्षी एव वदति एतदृचा अभ्यनूक्तं तावानस्य महिमा इति तस्यामेव व्याख्यातरूपायां गायत्र्याम् उदाहृतो मन्त्रः कथम् अकस्मात् ब्रह्म चतुष्पादभिदध्यात् गायत्र्याः एव महिमा अत्र उच्यते न तु ब्रह्मणः इत्येव किल आयाति योऽपि तत्र यद्वै तद्ब्रह्म इति ब्रह्मशब्दः सोऽपि छन्दसः प्रकृतत्वात् छन्दोविषय एव ब्रह्मशब्दोऽपि छन्दोविषयः नेतव्यः स एताम् एवं ब्रह्मोपनिषदं वेद इत्यत्र हि वेदोपनिषदमिति व्याचक्षते तस्मात् छन्दोभिधानात् न ब्रह्मणप्रकृतत्वम् इति चेत् नैष दोषः सिद्धान्तः उच्यते तथा चेतोर्पणनिगदात् तथा गायत्र्याख्यच्छन्दोद्वारेण तदनुगते ब्रह्मणि चेतोर्पणं चित्तसमाधानम् अनेन ब्राह्मणवाक्येन निगद्यते इति यतः गायत्र्याख्यच्छन्दोद्वारेण गायत्री द्वारा ब्रह्मणि चेतसः अर्पणं चेतसः अर्पणं नाम चेतसः स्थापनं ध्यानम् इत्यर्थः ध्यानं चेतोर्पणम् इत्यनेन ध्यानं विवक्षितं तथा ध्यानस्य अत्र चित्तसमाधानम् अनेन ब्राह्मणवाक्येन निगद्यते ध्यानस्य अत्र प्रतिपादितत्वात् गायत्री वा इदं सर्वम् इति न हि अक्षरसन्निवेशमात्रायाः गायत्र्याः सर्वात्मकत्वं सम्भवति इदमेव मुख्यं सिद्धान्तिनाम् एवञ्च गायत्रीत्वेन यद्यपि सर्वात्मकत्वं न भवति परन्तु गायत्री इति छन्दः ब्रह्मविकारः सर्वस्य ब्रह्मविकारत्वेन ब्रह्मात्मकत्वात् ब्रह्मणः सर्वात्मकत्वम् आदाय गायत्र्याः सर्वात्मकत्वम् उच्यते एवञ्च तस्मात् गायत्र्याख्यविकारे अनुगतं जगत्कारणं ब्रह्म तदिह सर्वम् इत्युच्यते इति न हि अक्षरसन्निवेशमात्रायाः गायत्र्याः सर्वात्मकत्वं सम्भवति तस्मात् यद्गायत्र्याख्यविकारे अनुगतं जगत्कारणं ब्रह्म तदिह सर्वम् इत्युच्यते ब्रह्म इव सर्वम् इत्युच्यते यथा सर्वं खल्विदं ब्रह्म इति कार्यञ्च कारणाद् अव्यतिरिक्तमिति वक्ष्यामः तदनन्यत्वम् आरम्भणशब्दादिभ्यः इत्यत्र तथा च अन्यत्रापि विकारद्वारेण ब्रह्मणः उपासनं दृश्यते अत्रैव इति न अन्यत्रापि किञ्चित् विकारद्वारेण ब्रह्मणः उपासनमेव इति दृश्यते एतं ह्येव बहुव्रजाः महत्युक्ते मीमांसन्ते एतम् अग्नौ अध्वर्यवः एतं महाव्रते छन्दोगाः इति एतं परमात्मानं बहुव्रजाः ऋग्वेदिनः महति उक्थे उक्ताख्ये शस्त्रे मीमांसन्ते इत्युक्ते उपासते इत्यर्थः एतम् अग्नौ अध्वर्यवः उपासते एतं महाव्रते छन्दोगाः उपासते इति सर्वत्र एवमेव द्रष्टव्यं तस्मादस्ति छन्दोभिधानेऽपि पूर्वस्मिन् वाक्ये चतुष्पाद् ब्रह्म निर्दिष्टं तदेव ज्योतिर्वाक्येऽपि परामृश्यते उपासनान्तरविधानाय इति एवञ्च छन्दोभिधानम् अत्र नास्ति इति न छन्दोभिधानमस्ति तद्वारा अजहल्लक्षणया गायत्री छन्दसा उपहितं ब्रह्म लक्ष्यते तदेव अत्र पूर्वस्मिन् प्रकरणे उपास्यत्वेन प्रतिपादितं तदेव इदानीम् अस्मिन् वाक्ये इदं सर्वं किम् अस्य अधिकरणस्य साक्षात् विचारविषयो न पूर्वस्मिन् प्रकरणे इदमस्ति तदेव अत्र अनुगृह्यते ज्योतिश्शब्देन तदेव परामृश्यते तदेव ज्योतिर्वाक्येऽपि परामृश्यते उपासनान्तरविधानाय इदञ्च उपासनान्तरम् अथ यदपरो दिवो ज्योतिः इति
यथा ब्रह्मविकारत्वात् गायत्र्याः तत्रापि ब्रह्म अनुगतम् इत्यतः तत्र सर्वात्मकम् तद्वत् वाग्विकारत्वं गायत्र्याः वर्तते एवं तस्मात् तत्रापि सर्वात्मकत्वं गायत्र्याः सर्वात्मकत्वं योजयितुं शक्यते वाग्विकारभूतायाः किं वाचः सर्वात्मकत्वं मुख्यं सर्वात्मकत्वं नास्ति किल नास्ति वाचः सर्वात्मकत्वं मुख्यं नास्ति तत् काल्पनिकमेव वक्तव्यम् इदं तावता इदं सर्वं भूतं सर्वं गायत्री एव इत्यत्र अमुख्यं सर्वात्मकत्वं किमर्थं वक्तव्यमिति अन्यत् सर्वं गायत्र्याः स्तुतिमुखेन उपासनं प्रतिपादयति इति स्वीकुर्मः भवति अत्र व्याख्यानेषु अनेकविधम् उपरि चिन्तनं भविष्यति एतद्विषये एतत्तु तस्य परममूलं तावदेव एतदुपरि बहु चिन्तनस्य अवकाशः अस्ति भवतः मुख्यमेव सर्वात्मकत्वं स्वीकर्तव्यम् इत्यत्र किञ्चित् दृढं नियामकं किञ्चित् अस्ति चेत् पश्यामः इतोपि चिन्तनीयं स्यात् चिन्तयितुं शक्यते तत्र अत एव तत्र इदम् एवं असति बाधके तदेव स्वीकर्तव्यम् इत्येव बाधकं नास्ति कश्चित् अर्थवादो वर्तते गायत्र्याः स्तुतिपरः इति कृत्वा मुख्यं सर्वात्मकत्वं त्यक्तव्यम् इति नास्ति सर्वं खलु इदं ब्रह्म इत्यत्रापि तथैव भोः अत्र ब्रह्मपदं वर्तते इति कश्चित् विशेषः मुख्योर्थः न त्यक्तः खलु अधिकं स्वीकृतं तावदेव इतः परं त्यज्यते अग्रे अपर आहा इति कश्चित् पक्षः तत्र कश्चित् प्रश्नः भवदुक्तरीत्या कर्तुं शक्यते अपर आहा इति पक्षान्तरम् उक्तं व्याख्यान्तरं किं क्रियते इदानीम् अजहल्लक्षणा उक्ता खलु मास्तु जहल्लक्षण एव भवतु इति अपर आहा साक्षादेव गायत्री शब्देन ब्रह्म प्रतिपाद्यते संख्यासामान्या इति यथा गायत्री चतुष्पदा षडक्षरैः पादैः तथा ब्रह्म चतुष्पाद इत्युक्तं खलु गायत्री चतुष्पदा षडक्षरैः चतुष्पदा षडक्षरविभागं कुर्मश्चेत् चतुष्पदा गायत्री ब्रह्म अपि चतुष्पात् इत्युक्त्वा वर्णनं कृतमस्ति तथा अन्यत्रापि छन्दोभिधायी शब्दः अर्थान्तरे संख्यासामान्यात् प्रयुज्यमानो दृश्यते तद्यथा ते वा एते पञ्च अन्ये दश सन्तः तत्कृतम् इत्युपक्रम्य आह सैषा विराडन्नादि अस्मिन् पक्षे इति अन्यत्रापि उच्यमानम् अस्ति अस्य कोऽर्थः अत्र रत्नप्रभायाम् अस्ति तथा इति तथा संवर्गविद्यायाम् अधिदैवतम् अग्निसूर्यचन्द्र अंहांसि वायौ लीयन्ते इत्युक्तम् अध्यात्मं वाक् चक्षुश्रोत्रमनांसि प्राणमपीयन्ति इत्युक्तं ते वा एते पञ्च अन्ये आधिदैविकाः पञ्च अन्ये आध्यात्मिकाः ते मिलित्वा दशसङ्ख्याकाः सन्तः कृतम् इत्युच्यन्ते सन्ति हि कृत त्रेता द्वापर कलि सम्यकानि चत्वारि द्यूतानि क्रमेण चतुरङ्क त्र्यङ्क द्व्यङ्क एकाङ्कानि तत्र कृतं दशात्मकं भवति एतत् सर्वं किमस्ति इत्युक्ते द्यूतक्रीडासम्बन्धितया चत्वारः अङ्काः चत्वारि द्यूतानि तत्र एकस्य द्यूतस्य चतुरङ्कं त्र्यङ्कं द्व्यङ्कम् एकाङ्कं तत्र कृतं द्वापर त्रेता कलि इत्येवं युगानां संज्ञाः तेषां द्यूतानां वर्तन्ते ये सर्वं तत्रत्य प्रकृतम् अत्र बहु नापेक्षते ते वा एते पञ्चान्ये दश सन्तः तत्कृतम् इति उपक्रम्य आह सैषा विराडन्नादि एवञ्च विराट् शब्दं विराट् पदं छन्दोवाचकं दशाक्षरा विराट् इति श्रुतेः इदानीं पञ्च मिलित्वा अत्र तत्रत्य वृत्तान्तः अनन्तरं पठ्यतां भोः तत्र भवति
अन्तर्भावात् 10 आगच्छति। तद्वदेव विराट् छन्दः, विराट् छन्दः दशाक्षरं छन्दः, विराट् दशाक्षरा इति श्रुतेः। दशत्वसाम्येन वायुवादयो विराट् इत्युच्यन्ते। एवञ्च दशत्वद्वारा वायुवादिषु कृतत्वं विराट्त्वं च ध्येयम् इति तत्र संवर्गविद्यायां सन्दर्भः। तत्र विराट्त्वध्यानात् सर्वं अस्य अन्नं भवति, अन्नं विराट् इति श्रुतेः। कृतत्वध्यानात् अन्नादो भवति, तस्य फलमुक्तम् इत्यादि वर्तते। इदं प्रकृते तावदेव अस्माकं किम् अपेक्षते इत्युक्ते छन्दो वाचकेन शब्देन अन्यत् किञ्चित् निर्दिश्यते इति दृश्यते। एतदर्थम् उदाहृतं तावदेव। एवञ्च किं जातम्, अपर आह इति पक्षे गायत्री शब्देन छन्दसि रूढेन जहल्लक्षणया ब्रह्म इव अत्र प्रतिपाद्यते। तस्मात् गायत्र्युपहितं ब्रह्म इत्यपि नास्ति, गायत्री शब्देन ब्रह्मैव उच्यते इति नीतम्। अस्मिन् पक्षे ब्रह्म इव अभिहितम् इति न छन्दोभिधानं सर्वथा अपि अस्ति। पूर्वस्मिन् वाक्ये प्रकृतं ब्रह्म। अत्र भाष्यकारैः पक्षे कस्मिन् पक्षे कः पक्षः ज्यायानिति नोक्तं, किञ्चित् परेषां रीत्या तदपि व्याख्यानं स्वीकृतम्। अत्र अपरः आह इत्यपरपदेन गौणत्वं स्वमतं नेति द्योतयति इति रत्नप्रभायाम् अस्ति। अपर आह इत्युक्तं किल, अत एव तस्मिन् पक्षे भाष्यकाराणां तथा आग्रहो नास्ति इत्येव अवगन्तव्यम् इति। यतः तत्र किं भवति, मुख्यार्थः सर्वात्मना त्यज्यते किल, सर्वथा मुख्यार्थं परित्यज्य जहल्लक्षणां स्वीकृत्य गायत्रीपदं ब्रह्मपरमेव इति नयनापेक्षया गायत्र्युपहितं ब्रह्म विवक्ष्यते चेत् मुख्यार्थत्यागो नास्ति इति कृत्वा तत् मम तथा नेष्टम् इति सूचयितुमेव अपर इति शब्दप्रयोगः कृतः इति रत्नप्रभाकाराणाम् आशयः। अस्तु, तथा स्वीकुर्मः। सर्वथापि पूर्वस्मिन् प्रकरणे ब्रह्मणः प्रकृतत्वम् अस्ति इति तावन्मात्रं न, भूतादिपादव्यपदेशोपपत्तेश्च एवम् इति पूर्वस्मिन् प्रकरणे एव विचारः। इतश्च एवम् अभ्युपगन्तव्यमस्ति। किं, पूर्वस्मिन् वाक्ये प्रकृतं ब्रह्म इति एतावता केवलम् उच्यते इति न, पूर्वस्मिन् वाक्ये ब्रह्म प्रकृतम् इति इत्यत्र कारणान्तरमपि अस्ति। यतः भूतादीन् पादान् व्यपदिशति तदप्यस्ति। भूतादीनि गायत्र्याः पादः भूतं न भवति, भूतं शरीरं, भूतपृथिवीशरीरहृदयादीनि निर्दिश्य आह सैषा चतुष्पदा, आदिशब्दो नास्ति, भूतपृथिवीशरीरहृदयानि निर्दिश्य, हृदयानि हि निर्दिश्य आह सैषा चतुष्पदा षड्विधा गायत्री इति। सैषा चतुष्पदा गायत्री इत्युक्तं। के गायत्र्याः पादाः, भूतं पृथिवी शरीरं हृदयम्, एवं 4 पादाः निर्दिष्टाः। न हि ब्रह्म अनाश्रयणे केवलस्य छन्दसः भूतादयः पादाः उपपद्यन्ते इति, तत्र उपपत्तिर्नास्ति। ब्रह्म चेत् सर्वात्मकत्वात् उपासनार्थं कञ्चन अंशं गृहीत्वा अयं ब्रह्मणः एकः पादः इत्यादि कल्पनं कर्तुं शक्यते। अपि च ब्रह्म अनाश्रयणे नेयं ऋक् सम्बध्येत तावानस्य महिमा इति। ऋचोपि सम्बन्धः सम्यक् वर्णयितुं न शक्येत। ब्रह्मणः अत्र अनाश्रयणे तावानस्य महिमा इति। कुतः इत्युक्ते अनया हि ऋचा स्वरसेन ब्रह्मैवाभिधीयते। कथञ्चित् भवता नेतुं शक्यते ब्रह्मपदेन गायत्री एव उच्यते इति, तत्र
तर्हि ब्रह्मपदं तत्र नास्ति, अस्ति वा? नास्ति, ब्रह्मपदं नास्ति। किं ब्रह्मपद अस्य इत्यनेन गायत्री उच्यते इति उक्तं, परन्तु गायत्र्याः कथनापेक्षया अत्र ब्रह्मैव कथ्यते इति तु स्वारस्येन अस्माभिः लभ्यते। तत् स्वारस्यं त्यक्तव्यं स्यात्। अनया हि ऋचा स्वरसेन ब्रह्मैव अभिधीयते। पादोस्य सर्वाभूतानि त्रिपादस्यामृतं दिवि इति सर्वात्मत्वोपपत्तेः इति। स्वारस्ये कारणं किं? सर्वात्मत्वं। तत्रापि सर्वात्मत्वं कथ्यते। पादोस्य सर्वाभूतानि त्रिपादस्यामृतं दिवि, अस्य दिवि द्विलोकसम्बन्धी पादत्रयमस्ति, एतल्लोकसम्बन्धी एकः पादः वर्तते इत्येवं रूपेण विभागं कृत्वा यत् कथनं तद् ब्रह्मपरत्वे स्वरसं भवति इति तु स्पष्टं। तावन्मात्रं न, पुरुषसूक्तेपि इयं ऋक् ब्रह्मपरतया एव समाम्नायते। पुरुषसूक्तं ब्रह्मपरं, तत्रापि इयं ऋक् वर्तते, तदपि अत्र प्रत्यभिज्ञायते। इदं सर्वम् अत्र ब्रह्मणो गमकम् इति। स्मृतिश्च ब्रह्मणः एवं रूपतां दर्शयति। स्मृतिश्च विष्टभ्याहम् इदं कृत्स्नम् एकांशेन स्थितो जगत्। जगत् एकांशः, एकांशेन अहम् अत्र स्थितः। विष्टभ्याहम् इदं कृत्स्नम् एकांशेन स्थितो जगत् इति गीतायां। यद्वै तद् ब्रह्म इति च निर्देशः एवं सति मुख्यार्थः उपपद्यते। अयं च अपरो विशेषः। यद्वै तद् ब्रह्म इति निर्देशो वर्तते अत्रैव। अयं च निर्देशः अत्र ब्रह्मपरत्वस्वीकार्य अस्माकं पक्षे सम्यक् उपपद्यते। भवत्पक्षे किं कर्तव्यम् इत्युक्ते कथञ्चित् वेदपरत्वम् उक्त्वा अनन्तरं छन्दःपरत्वं वक्तव्यं। ब्रह्मशब्दस्य गायत्री छन्दसि शक्तिर्नास्ति, वेदः इत्यर्थे शक्तिरस्ति। परत्वं स्वीकृत्य, वेदपरत्वे शक्तं ब्रह्मपदं स्वीकृत्य तस्य कथञ्चित् गायत्री छन्दःपरत्वं वक्तव्यं, लक्षणया एव वक्तव्यं। मया तु तत्र शक्त्या वक्तुं शक्यते, यद्वै तद्ब्रह्म इति वाक्ये इति अयं निर्देशोऽपि मुख्यार्थे मया योजयितुं शक्यते। ते वा एते पञ्चब्रह्मपुरुषाः इति च हृदयसुषिषु ब्रह्मपुरुषश्रुतिः ब्रह्मसम्बन्धितायां विवक्षितायां सम्भवति। इदम् अस्माभिः न पठितम्। अत्रैव अग्रे अस्य अनुवृत्तिः अस्ति। तत्र ते वा एते ब्रह्मपुरुषाः इत्यारभ्यते। पश्यन्तु, त्रयोदशखण्डे अस्माभिः 12 खण्डः पूर्णतया पठिताः। अग्रे त्रयोदशखण्डे किं भवति? ते वा एते ब्रह्मपुरुषाः इत्यस्ति। ब्रह्मपुरुषः इत्युक्ते राजपुरुषः इतिवत् प्रयोगः। द्वारपालत्वेन ब्रह्मपुरुषाः इति कल्पना कृता तत्र एका। के इन्द्रियाणि, इन्द्रियाणामेव कल्पना कृता इति चिन्तयामि। चतुर्दिक्षु ऊर्ध्वञ्च पञ्चसुषयः छिद्राणि सन्ति। पञ्चसुषयः, शरीरे पञ्चसुषयः छिद्राणि सन्ति। एते नगरस्य प्रागादिद्वारेषु क्रमेण प्राणध्यान अपान समान उदानः पञ्चद्वारपालाः ध्यानार्थं श्रुत्या कल्पिताः। एते इन्द्रियाणि द्वारपालाः भवन्ति। इदं ब्रह्मपुरं शरीरं, तत्र ब्रह्मैव राजा वर्तते। तस्य इन्द्रियाणि तत्र पालनार्थं द्वारपालानि वर्तन्ते। पञ्चवायवः, पञ्चवायवः इन्द्रियाणि च गृहीतानि वा? इन्द्रियाणि वा प्राणाः वा? प्राणाः इति। अस्तु, एवं द्रष्टव्यं वा? नास्तु, रत्नप्रभायामस्ति किल। प्रकृते किम् अपेक्षते? एतावदेव अपेक्षते। ब्रह्मपुरुषाः इत्यस्ति। एते पञ्चब्रह्मपुरुषाः। ब्रह्मपुरुषाः इत्युक्ते राजपुरुषाः इतिवत्। ब्रह्म राजस्थानीयं,
तस्य द्वारपालत्वेन एते प्राणाः पञ्च प्राणाः एव खलु पञ्चप्राणाः कल्पिताः उपासनार्थं कल्पिताः इदं च कल्पनं कदा सङ्गच्छते अन्तः विद्यमानस्य ब्रह्मत्वे खलु सङ्गच्छते पूर्वसम्बन्धी इदमपि तर्हि ते वा एते पञ्च ब्रह्मपुरुषाः इति हृदयसुषिषु ब्रह्मपुरुषश्रुतिः ब्रह्मसम्बन्धितायां विवक्षितायां सम्भवति हृदयसुषिषु हृदयपर्यन्तम् आगतं पूर्वं शरीरं तस्मिन् अन्तः हृदयम् इति आगतं तस्मिन् हृदये पञ्चसुषयः वर्तन्ते द्वाराणि सुषिराणि द्वाराणि वर्तन्ते तत्र प्राणाः भवन्ति ते ब्रह्मपुरुषाः इत्युक्तं तर्हि अन्तः विद्यमानस्य ब्रह्मत्वं वक्तव्यम् इति इयं श्रुतिः ब्रह्मपुरुषश्रुतिः ब्रह्मपुरुषः इति शब्दः ब्रह्मसम्बन्धितायां विवक्षितायां ब्रह्मसम्बन्धी पुरुषः ब्रह्मपुरुषः तर्हि ब्रह्मसम्बन्धित्वं विना इदं न सङ्गच्छते तस्मादस्ति पूर्वस्मिन् वाक्ये ब्रह्म प्रकृतं पूर्वस्मिन् वाक्ये ब्रह्मणः प्रकृतत्वम् अस्त्येव तदेव ब्रह्म ज्योतिर्वाक्ये द्विसम्बन्धात् प्रत्यभिज्ञायमानं परामृश्यते इति स्थितं जातं खलु अथ यद् अतः परो दिवो यद् अतः परः यत् अतः परो दिवो ज्योतिः इत्यत्र यच्छब्देन पूर्वस्मिन् प्रकरणे प्रकृतं ब्रह्म यच्छब्देन परामृश्यते तदपि द्विलोकसम्बन्धित्वेन उच्यते चतुष्पात् ब्रह्म पूर्वस्मिन् खण्डे प्रकृतं तत्र द्विसम्बन्धि पादत्रयमस्ति इत्युक्तं तदेव द्विसम्बन्धिपादत्रयम् अस्मिन् वाक्ये उपासनान्तरविधानपूर्वकं वर्ण्यते इति लभ्यते अथ यदतः परो दिवो ज्योतिर्दीप्यते तर्हि ज्योतिशब्देन ब्रह्मैव ग्राह्यं न तु भूतज्योतिः इति तत्र एका शङ्का पूर्वपक्षिणा कृता आसीत् विभक्तिभेदेन प्रत्यभिज्ञायाः अवरोधो भवति प्रत्यभिज्ञा अत्र नास्ति द्विसम्बन्धित्वेन प्रत्यभिज्ञायते इति खलु वक्तव्यं द्विसम्बन्धिपादत्रयम् उक्तं तदेव पादत्रयं द्विसम्बन्धित्वेन इह अस्मिन् प्रकरणे प्रत्यभिज्ञायते इति वक्तव्यं परन्तु प्रत्यभिज्ञायते इति वक्तुं न शक्यते विभक्तिवैलक्षण्येन प्रत्यभिज्ञायाः भङ्गो भवति इति कथं विभक्तिवैलक्षण्यं त्रिपादस्यामृतं दिवि इति तत्र दिवि वर्तते इत्यस्ति अत्र दिवः परो दिवो ज्योतिः इत्यस्ति पञ्चमी निर्देशः अत्र अस्ति तत्र सप्तमी निर्देशः अस्ति तर्हि द्विलोकाधिकरणकत्वेन तत्र ज्ञायते अत्र द्विमर्यादत्वेन ज्ञायते द्विलोक अवधिकत्वेन ज्ञायते इति कृत्वा ज्ञायमानस्तु पदार्थः एक एव इति अकस्मात् निर्णेतुं कथं शक्यते इति शङ्कायाः समाधानार्थम् अग्रिमं सूत्रम् उपदेशभेदात् नेति चेन्न उभयस्मिन्नप्यविरोधात् यदप्येतदुक्तं पूर्वत्र त्रिपादस्यामृतं दिवि इति सप्तम्या द्यौराधारत्वेन उपदिष्टा इह पुनः अथ यद् अतः परो दिवः इति पञ्चम्या मर्यादात्वेन तस्मात् उपदेशभेदात् न तस्य इह प्रत्यभिज्ञानमस्ति इति तत्परिहर्तव्यम् अवगतं वा सप्तम्या निर्देशो वर्तते तर्हि द्विराधारत्वेन द्विलोकः द्यौः आधारत्वेन निर्दिष्टा उपदिष्टा अस्ति मर्यादात्वेन निर्दिष्टा इति कृत्वा प्रत्यभिज्ञा नास्ति किल इति चेत् तत् परिहर्तव्यम् अत्रोच्यते नायं दोषः उभयस्मिन्नप्यविरोधात् उभयस्मिन्नपि सप्तम्यन्ते पञ्चम्यन्ते च उपदेशे न प्रत्यभिज्ञानं विरुध्यते प्रत्यभिज्ञाने विरोधो नास्ति कुतः यथा लोके वृक्षाग्रसम्बद्धोऽपि श्येनः उभयथा उपदिश्यमानो दृश्यते वृक्षाग्रे श्येनः वृक्षाग्रात् परतः श्येनः इति लौकिकदृष्टान्तः प्रदर्शितः कश्चन श्येनः अस्ति वृक्षाग्रे वर्तते वृक्षस्य
सर्वोपरि अग्रे कश्चित् श्येनपक्षी तिष्ठति। इदानीं वृक्षाग्रे स्थितः एव श्येनः अग्रसम्बद्धः श्येनः द्वेधा उपदेष्टुं शक्यते खलु। अग्रे तिष्ठति, अग्रात् परतः अस्ति, शक्यते। अग्रात् परतः अस्ति इत्युक्तवने सति अग्रे न तिष्ठति इति आयाति वा? तर्हि विरोधः स्यात्। श्येनः अग्रात् परतः अस्ति, वृक्षाग्रात् परतः दृश्यतां कश्चन श्येनः वर्तते, एवं वक्तुं शक्यते। एतावता अग्रे न तिष्ठति इति न आयाति। किमर्थमित्युक्ते अग्रे तिष्ठतः अपि श्येनपक्षिणः शरीरभागः अग्रात् अग्रे खलु वर्तते, अग्रात् परतः खलु वर्तते। अग्रात् परतः, अग्रात् परतः यः आकाशभागः तत्र खलु तस्य शरीरं व्याप्तं वर्तते इति कृत्वा अयं श्येनपक्षी वृक्षाग्रात् परतः इत्यपि वक्तुं शक्यते, तथा वृक्षाग्रे इत्यपि वक्तुं शक्यते। वृक्षाग्रे तिष्ठतोपि तस्य वृक्षाग्रात् परदेशसम्बन्धो वर्तते इति कृत्वा परतः अस्ति। वृक्षं तत्र अवधिः, वृक्षः अवधिः। एवञ्च विवक्षाभेदेन विरोधो नास्ति इति। विरोधः कदा स्यात्? वृक्षाग्रात् परतः इति यदा उच्यते, वृक्षाग्रात् परतो विद्यमानश्येनः वृक्षाग्रे न भवति, एवं स्यात् चेत् विरोधो भवति। तथा नास्ति। वृक्षाग्रात् परतो विद्यमानोपि वृक्षे भवितुम् अर्हति इत्येव। यथा लोके वृक्षाग्रसम्बद्धोऽपि श्येनः उभयथा उपदिश्यमानो दृश्यते, वृक्षाग्रे श्येनः वृक्षाग्रात् परतः श्येनः इति च। एवं दिव्येव ब्रह्मणः दिव्येव सद्ब्रह्म दिवः परम् इत्युपदिश्यते। दिवि उभयथा अस्तु, पाठभेदः। इयमेका व्याख्या। अत्रापि अपर आह व्याख्यान्तरं। यथा लोके वृक्षाग्रेण असम्बद्धोऽपि श्येनः उभयथा उपदिश्यमानो दृश्यते इति। वृक्षाग्रेण सम्बद्धश्येनः, पूर्वं सम्बद्धश्येनः इति व्याख्यानम्। इदानीं वृक्षाग्रेण असम्बद्धोऽपि श्येनः उभयथा उपदिश्यमानो दृश्यते। वृक्षाग्रे श्येनः वृक्षाग्रात् परतः श्येनः इति च। वस्तुगत्या श्येनः वृक्षाग्रेण सम्बद्ध एव न, सः आकाशस्य उपरि डयमानः अस्ति। आकाशे डयमानं श्येनं प्रदर्शयितुं शाखाग्रे चन्द्रः इतिवत् वृक्षाग्रे श्येनः इति प्रदर्श्यते इति चिन्त्यताम्। तर्हि तत्र वृक्षः उपलक्षणं, वृक्षाग्रम् उपलक्षणं, वृक्षाग्रम् उपलक्षणं कृत्वा वृक्षाग्रे श्येनः, वृक्षाग्रोपलक्षितं श्येनं उपदेष्टुं द्वेधा उपदेशः सम्भवति किल। वृक्षाग्रे श्येनः इत्यपि उपदेशः सम्भवति, वृक्षाग्रात् परतः श्येनः इत्यपि उपदेशः सम्भवति। उपलक्षणविधया वृक्षाग्रम् अत्र गृहीतमस्ति। एवं वा भवतु। इदानीं किं भवति? उभयतापि ब्रह्मणः उपदेशः। ब्रह्म तु द्विलोकेनापि सम्बद्धं नास्ति, अन्यलोकेनापि सम्बद्धं नास्ति। तादृशं ब्रह्मणः स्वरूपं यदि निर्देष्टुम् इष्टं तर्हि द्विलोकात् परः, द्विलोके दिवि इति वा दिवः परः इति वा, उभयथापि द्विलोकस्तु ब्रह्मणः उपलक्षणमेव इत्येवं रीत्या उपलक्षणविधया निर्देशः इति स्वीकारेपि उभयथा उपदेशः सम्भवति इति अपरः आह इति व्याख्यानम्। यथा लोके वृक्षाग्रेण असम्बद्धोऽपि श्येनः उभयथा उपदिश्यमानो दृश्यते, वृक्षाग्रे श्येनः वृक्षाग्रात् परतः श्येनः इति च। एवञ्च दिवः परमपि सद्ब्रह्म दिवि इत्युपदिश्यते। दिवः परमपि विद्यमानं दिवि इति उपदिश्यते। द्विलोकेन सम्बद्धम् इति विवक्षा नास्ति। इदानीम् असम्बद्धमेव स्वरूपम् उपलक्षणविधया
द्विलोकसम्बन्धित्वेन प्रदर्शितम् इति भविष्यति उपलक्षणपक्षे। दिवः परमपि सद्ब्रह्म दिवि इत्युपदिश्यते तस्मादस्ति पूर्वनिर्दिष्टस्य ब्रह्मणः इह प्रत्यभिज्ञानं। पूर्वप्रकरणे निर्दिष्टस्य इह प्रत्यभिज्ञानं भवति तस्मात् ज्योतिश्शब्देन अतः परमेव ब्रह्म ज्योतिश्शब्दप्रतिपाद्यम् इति सिद्धम्। समाप्तम्। इतः परं छान्दोग्यं नास्ति। अग्रिमाधिकरणं कौशीतकीब्राह्मणोपनिषदि विद्यमानः एकः सन्दर्भः। कौशीतक्युपनिषत् इति दशोपनिषत्सु न परिगणितम्, ततो बहिः वर्तते। तत्र अस्ति, अत्र विषयवाक्यं तृतीये खण्डे वर्तते, गत्वा पश्यन्तु। तत्र तस्मिन् अधिकरणे प्राणस्तथानुगमादिति प्राणशब्दमेव गृहीत्वा विचारः। अत्र किञ्चित् विषयवाक्यम् आगच्छति। तस्मिन् विषयवाक्ये प्राणः इति शब्दः, प्राणोऽस्मि प्रज्ञात्मा इत्येकं वाक्यम्। अत्र प्राणशब्दस्य परमात्मपरत्वं निर्णेतुं तदधिकरणं प्रवृत्तं वर्तते। अत्र कः विशेषः इत्युक्त्वा अद्य अहं समापयामि। अस्मिन् अधिकरणे प्राणपदस्य ब्रह्मपरत्वं पूर्वमेव अस्माभिः एकं स्थलमादाय उक्तं। तावता इदं विचारणीयं न इति न। यदि युक्त्यन्तरेण निर्णेतव्यं तर्हि पुनः विचारणीयमेव। एकस्मिन् प्रकरणे एकस्मिन् सन्दर्भे एकं वाक्यं प्राणपदघटितं वाक्यं ब्रह्मपरम् इत्येतावता उपनिषत्सु सर्वत्र प्राणपदघटितं वाक्यं ब्रह्मपरम् इति न आयाति, एवं किल? अत्र तर्हि प्राणपदं वर्तते, ब्रह्मपरत्वं निर्णेतव्यं। लिङ्गेन निर्णयः सम्भवति किल? इत्युक्ते लिङ्गमस्ति, तर्हि लिङ्गेनैव निर्णयो भवतु इत्युक्ते तथा न। अत्र बहूनि लिङ्गानि, बहूनां प्रतिपादकानि लिङ्गानि सन्ति, तुल्यबलानि। अयं क्लेशः। प्राणस्यापि लिङ्गमस्ति, भूतप्राणस्य नाम पञ्चवृत्तिप्राणस्य, भूतप्राणः इति न वक्तव्यं, पञ्चवृत्तिप्राणस्य लिङ्गं वर्तते। परमात्मनः अपि लिङ्गं वर्तते, इन्द्रस्य लिङ्गं वर्तते, देवताविशेषस्यापि लिङ्गं वर्तते। देवता न, जीवस्य लिङ्गं वर्तते, इन्द्ररूपायाः देवतायाः लिङ्गं वर्तते। इत्येवं बहूनि लिङ्गानि अत्र सङ्कीर्णानि सन्ति। बहूनां लिङ्गानाम् अत्र सङ्कीर्णत्वात् बलाबलभावो नैव अवगम्यते इति कृत्वा आकाशाधिकरणे वा प्राणाधिकरणे वा कथमासीत्, बहूनि लिङ्गानि, ब्रह्मण एव लिङ्गानि बहूनि आसन्, अन्यस्य लिङ्गमेव नास्ति, ब्रह्मण एव लिङ्गानि बहूनि तत्र उपलब्धानि इति अनन्यथा सिद्धानि इति कृत्वा तैः लिङ्गैः प्राणपदं वा आकाशपदं वा ब्रह्मपरम् इति निर्णीतं, रूढिपरित्यक्ता। परन्तु अत्र तद्वत् रूढिपरित्यागः कर्तुं न शक्यते। कुतः? तस्यैव लिङ्गानि सन्ति इति वक्तुं न शक्यते। तस्यापि लिङ्गमस्ति, अन्यस्यापि लिङ्गमस्ति इति स्थितौ कथं ब्रह्मपरत्वं निर्णेतव्यम् इत्युक्ते, एवं स्थिते लिङ्गेन निर्णयः कर्तुं न शक्यते इत्येव। एवं यदि वर्तते तर्हि लिङ्गेन निर्णयः कर्तुं न शक्यते। तस्मात् लिङ्गेन नाम ब्रह्मलिङ्गं, ब्रह्मणः सूचकं किञ्चित् वर्तते इति कृत्वा निर्णयः कर्तुं न शक्यते। तस्मात् प्रकरणतात्पर्यलिङ्गेन निर्णयः कर्तव्यः। पूर्वं लिङ्गं नाम प्रकरणतात्पर्यलिङ्गं न, अनुमापकं लिङ्गम्, अनुमापकेन लिङ्गेन निर्णयः कर्तुं न शक्यते इति कृत्वा अत्र प्रकरणतात्पर्यलिङ्गं किञ्चित् आनेतव्यं। यथा आनन्दमयाधिकरणे अभ्यासः आनीतः, तद्वदेव अत्र उपक्रमोपसंहाराभ्यां निर्णयः क्रियते इति। एवञ्च उपक्रमोपसंहारौ इति अस्ति किल, लिङ्गं तात्पर्यनिर्णये इति षड्विधतात्पर्यलिङ्गेषु अभ्यासोऽपि अस्ति। एवम् उपक्रमोपसंहारौ, एकविषयक उपक्रमोपसंहारौ इत्यस्ति।
तर्हि एकविषयकाभ्याम् उपक्रमोपसंहाराभ्याम् अत्र ब्रह्मपरत्वं निर्णेतव्यम् इति एवं प्रकरणम् इदं ब्रह्मपरं तद्वशात् इदं प्राणपदम् अत्र ब्रह्मपरम् इति निर्णीतं भविष्यति इति अस्य अधिकरणस्य विशेषः। इदं स्मृत्वा आगन्तव्यं, श्वः पुनः वक्तुं न शक्यते। श्वः अधिकरणं पठामः। तथा न, तत्र मीमांसकमतेपि लिङ्गदर्शनाच्च इत्येवं सूत्राणि भवन्ति। मीमांसकैरेव अर्थद्वयेन लिङ्गपदं प्रयुज्यते। श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्या इत्यत्र एकं लिङ्गं, श्रुतिलिङ्गानां मध्ये एकं लिङ्गं, तच्च लिङ्गम् अर्थसामर्थ्यम् अथवा शब्दसामर्थ्यं। तत्र शब्दसामर्थ्यरूपं लिङ्गं मन्त्रस्यैव विनियोजकं, शब्दसामर्थ्यरूपं लिङ्गं शब्दस्यैव विनियोजकं भवति। शब्दात्मकम् अङ्गं नाम मन्त्र एव खलु। यागे शब्दात्मकम् अङ्गम् इत्युक्ते मन्त्र एव, अन्यत् किं वर्तते? दुर्लभं किञ्चिदस्ति, रथघोषः इत्यादिकं किञ्चिदस्ति, तदस्तु। प्रायेण अर्थद्वारा शब्दात्मकम् अङ्गं नाम मन्त्र एव। अर्थद्वारा अर्थप्रतिपादनद्वारा शब्दात्मकम् अङ्गं नाम मन्त्र एव किल। तस्मात् मन्त्रस्य विनियोगाय शब्दसामर्थ्यरूपं लिङ्गं स्वीक्रियते। अर्थं दृष्ट्वा अर्थोपि अर्थसामर्थ्यमपि लिङ्गमित्युच्यते। तत्र अर्थसामर्थ्यं नाम पदार्थस्य सामर्थ्यं, तत् प्रयोजनरूपं सामर्थ्यं विवक्षितम्। अर्थक्रियाकारित्वरूपं सामर्थ्यं, स्वधितिना अवद्यति, स्रुवेण अवद्यति इत्यादि स्थले स्रुवं कस्य अवदानाय प्रभवति इति तत्र तस्य कीदृशं सामर्थ्यं, वस्तुनः सामर्थ्यं, वस्तुनः किं कार्यकरणे सामर्थ्यम् इति दृष्ट्वा विनियोगः क्रियते। एतादृशमेव तत्र स्वीकृतं दृश्यते। अर्थपदस्य प्रयोजनमित्यर्थो न, अर्थपदस्य पदार्थः इत्यर्थः। पदार्थस्य सामर्थ्यं नाम कार्यकारित्वं दृष्ट्वा कीदृशकार्यकारित्वं, तद्दृष्टमेव कार्यकारित्वं वक्तव्यं। कीदृशकार्यकारित्वम् इति दृष्ट्वा यदा विनियोगः क्रियते तत्र अर्थसामर्थ्यम् इति व्यवहारः। एतदपेक्षया अन्यदपि लिङ्गं मीमांसा सूत्रेषु लिङ्गदर्शनाच्च इत्यादि सूत्राणि प्रायेण प्रत्यधिकरणमिव लिङ्गदर्शनाच्च इत्येकं सूत्रं भवति। प्रायेण बहुत्र लिङ्गदर्शनाच्च इति सूत्रं। तत्र लिङ्गदर्शनं नाम किं क्रियते, प्रकारान्तरेण निर्णयं कृत्वा एवं यदि उच्यते तदानीमेव इदं सङ्गच्छते इति दर्शयति। अत एव अतिदेशः सम्भवति। कश्चन प्रकृतिविकृतिभावः निर्णीयते इति मन्यताम्। अयमेव अस्य प्रकृतिः इति निर्णीतम्। अस्मिन् प्रकृतिविकृतिभावे प्रकारान्तरेण निर्णीते सति तत्र एकं लिङ्गं प्रदर्श्यते। अत एव तत् प्रकरणे इदमपि सङ्गच्छते। इयमेव अस्य प्रकृतिश्चेत् ततः अतिदेशो भवति। ततः अतिदेशो जातः इत्यत्र गमकम् उच्यते। अत एव इदम् अत्र अनुष्ठेयत्वेन दृश्यते। अत एव ज्ञायते इदं तस्य प्रकृतिः इति, इयं प्रकृतिः इति ज्ञायते। एवं रीत्या तत्र सूचकानि चिह्नानि अनुमापकानि लिङ्गानि तत्र लिङ्गम् इति शब्देन व्यवहृतानि वर्तन्ते। तत् श्रुतिलिङ्गादीनां मध्ये विद्यमानं लिङ्गं न। एवं लिङ्गम् इत्युच्यते। अत एव तद् उपपद्यते। एवम् अग्निशोमीय विकृतिर्वा आग्नेय विकृतिर्वा शङ्का भवति। तादृशस्थले इदं दृश्यते। अत एव ज्ञायते। एवम् उच्यते किल। एवञ्च उपपत्तिप्रदर्शनम्। उपपत्तिमुखेन प्रकृतसिद्धान्तस्य दृढीकरणं
दृढीकरणाय यदा उपपत्तयः आनीयन्ते तत्सर्वं लिङ्गम् इति शब्देन तत्र जैमिनिना गृह्यते तदेव अत्रापि आकाशस्तल्लिङ्गात् अत एव प्राणः इत्यादि स्थले लिङ्गशब्देन ग्राह्यम् अस्तु।